ॐ श्री साई सहस्रनामस्तोत्रम् ध्यानम्। ब्रह्मानन्दं परमसुखदं केवलं ज्ञानमूर्तिं द्वन्द्वातीतं गगनसदृशं तत्त्वमस्यादिलक्ष्यम् एकं नित्यं विमलमचलं सर्वधी साक्षिभूतं साईनाथं त्रिगुणरहितं सद्गुरुं तं नमामि। स्तोत्रम्। अखण्डसच्चिदानन्दश्चाखिलजीववत्सलः अखिलवस्तुविस्तारश्चाक्षराज्ञाभिवन्दितः अखिलचेतनाविष्टश्चाखिलवेदसम्प्रदः अखिलाण्डेशरूपोऽपि पिण्डे पिण्डे प्रतिष्ठितः अग्रणीरग्रभूमा च अगणितगुणस्तथा अघौघसन्निभत्ती च अचिन्त्यमहिमाचलः अच्युतश्च तथाजश्च अजातशत्रुरेव च अज्ञानतिमिरान्धानां चक्षुरुन्मीलनक्षमः आजन्मस्थितिनाशश्च अणिमादिविभूषितः अत्युन्नतधुनिज्वालामाग्नयैव निवर्तकः अत्युल्बणमहासत्पादपि भक्तसुरक्षिता अतितीव्रतपस्तप्तश्चातिनम्रस्वभावकः अन्नदानसदानिष्ठः अतिथिभुक्तशेषभुक् अदृश्यलोकसञ्चारी अदृष्टपूर्वदर्शिता अद्वैतवस्तुतत्त्वज्ञ अद्वैतानन्दवर्षकः अद्भुतानन्तशक्तिश्च अधिष्ठानो ह्यधोक्षजः अधर्मतरुच्छेता अधियज्ञः स एव च अधिभूतोऽधिदैवश्च तथाध्यक्ष इतीरितः अनघोऽनन्तनामा च अनन्तगुणभूषणः अनन्तमूर्त्यनन्तश्च अनन्तशक्तिसंयुतः अनन्ताश्चर्यवीर्याश्च नह्लकातिमानितः अनवरतसमाधिस्थः अनाथपरिरक्षकः अनन्यप्रेमसंहृष्टः गुरुपादविलीनहृत् अनाथृताष्टसिद्धिश्च अनामयपदप्रदः अनादिमत्परब्रह्मा अनाहतदिवाकरः अनिर्देश्यवपुश्चैव अनिमेषेक्षितप्रजः अनुग्रहार्थमूर्तिश्च अनुवर्तितवेङ्कुशः अनेकदिव्यमूर्तिश्च अनेकाद्भुतदर्शनः अनेकजन्मजं पापं स्मृतिमात्रेण हारकः अनेकजन्मवृत्तान्तं सविस्तारमुदीरयन् अनेकजन्मसम्प्राप्तकर्मबन्धविदारणः अनेकजन्मसंसिद्धशक्तिज्ञानस्वरूपवान् अन्तर्बहिश्च सर्वत्र व्याप्ताखिलचराचरः अन्तर्हृदय आकाशः अन्तकालेऽपि रक्षकः अन्तर्याम्यन्तरात्मा हि अन्नवस्त्रेप्सितप्रदः अपराजितशक्तिश्च अपरिग्रहभूषितः अपवर्गप्रदाता च अपवर्गमयो हि सः अपान्तरात्मरूपेण स्रष्टुरिष्टप्रवर्तकः अपावृतकृपागारो अपारज्ञानशक्तिमान् तथा पार्थिवदेहस्थ अपां पुष्पनिबोधकः अप्रपञ्चो प्रमत्तश्च अप्रमेयगुणाकरः अप्राकृतवपुश्चैव अप्राकृतपराक्रमः अप्रार्थितेष्टदाता वै अब्दुल्लादिपरागतिः अभयं सर्वभूतेभ्यो ददामीति व्रतेजसः अभिमानातिदूरश्च अभिषेक च मत्कृतिः अभीष्टवरवर्षी च अभीक्ष्णदिव्यशक्तिभृत् अभेदानन्दसन्धाता अमत्योऽमृतवाक्स्मृतिः अरविन्दतलाक्षश्च तथामितपराक्रमः अरिषड्वर्गनाशी च अरिष्टघ्नोर्हसत्तमः अलभ्यलाभसन्धाता अल्पदानसुतोषितः अल्लानाम सदा वक्ता अलम्बुद्ध्या स्वलङ्कृतः अवतारित सर्वेषु अवधीरितवैभवः अवलम्ब्य स्वपदाब्जः अवलीयेति विश्रुतः अवधूताखिलोपाधि अविशिष्टः स एव हि अवशिष्टस्वकार्यार्थे त्यक्तदेहं प्रविष्टवान् अवाक्पाणिपादोरुः अवाङ्मानसगोचरः अवाप्तसर्वकामोऽपि कर्मण्येव प्रतिष्ठितः
अविच्छिन्नाग्निहोत्रश्च अविच्छिन्नसुखप्रदः अवीक्षितदिगन्तस्था प्रजापालननिष्ठितः अव्याजकरुणासिन्धुरव्याहते श्रीदेशगः अव्याहृतोपदेशश्च अव्याहतसुखप्रदः अशक्यशक्यकर्ता च अशुभाशयशुद्धिकृत् अशेषभूतहृत्साणु अशोकमोहशृङ्खलः अष्टैश्वर्ययुतत्यागी अष्टसिद्धिपराङ्मुखः असंयोगयुक्तात्मा असङ्गदृढशस्त्रभृत् असङ्ख्येयावतारेषु ऋणानुबन्धिरक्षितः अहं ब्रह्मस्थितप्रज्ञः अहं भावविवर्जितः अहं त्वञ्च त्वमेवाहमिति तत्त्वप्रबोधकः अहेतुककृपासिन्धुरहिंसानिरतस्तथा अक्षीणसौहृदोक्षयस्तथा क्षयसुखप्रदः अक्षरादपि कूटस्थादुत्तमपुरुषोत्तमः आखुवाहनमूर्तिश्च आगमात्यन्तसन्नतः आगमातीतसद्भाव आचार्यपरमस्तथा आत्मानुभवसन्तुष्टो आत्मविद्याविशारदः आत्मानन्दप्रकाशश्च आत्मैव परमात्मदृक् आत्मैकसर्वभूतात्मा आत्मा रामः स आत्मवान् आदित्यमध्यवर्ती च आदिमध्यान्तवर्जितः आनन्द परमानन्द तथानन्दप्रदो हि सः आनाकमातृताग्नश्च आनतावननिवृत्तिः आपदामपहत्ता च आपद्बान्धवः एव हि आफ्रिकागतवैद्याय परमानन्ददायकः आयुरारोग्यदाता च आत्तत्राणपरायणः आरोपणापवादैश्च मायायोगवियोगकृत् आविष्कृततिरोधत्ता बहुरूपविडम्बनः आर्द्रचिन्तेन भक्तानां सदानुग्रहवर्षकः आशापाशविमुक्तश्च आशापाशविमोचकः इच्छाधीनजगत्सर्व इच्छाधीनवपुस्तथा इष्टेप्सिताथ दाता च इच्छामोहनिवर्तकः इच्छोत्तदुःखसञ्चेत इन्द्रियाराधितत्पः इन्दिरारमणाह्लादी नाम साहस्रपूतहृत् इन्दीवरदलज्योतिर्लोचनालङ्कृताननः इन्दुशीतलभाषी च इन्दुवत्प्रियदर्शनः इष्टापूतसतैर्लब्धः इष्टदैवस्वरूपधृत् इष्टिकादानसुप्रीत इष्टिकालयरक्षितः ईशासक्तमनोबुद्धि ईशाराधनतत्परः ईशिताखिलदेवश्च ईशावास्यार्थसूचकः उच्चारणाधृते भक्तहृदान्त उपदेशकः उत्तमोत्तममार्गी च उत्तमोत्तारकर्मकृत् उदासीनवदासीन उद्धरामीत्युदीरकः उद्धवाय मया प्रोक्तं भागवतमिति ब्रुवन् उन्मत्तस्वाभिगोप्ता च उन्मत्तवेषनामधृत् उपद्रवनिवारी च उपांशुजपबोधकः उमेशामेशयुक्तात्मा ऊर्जितभक्तिलक्षणः ऊर्जितवाक्प्रदाता च ऊर्ध्वरेतस्तथैव च ऊर्ध्वमूलमधः शाखामस्वत्थं भस्मसात्करः ऊर्ध्वगतिविधाता च ऊर्ध्वबद्धत्विकेतनः ऋजोरुतम्बरप्रज्ञरुणक्लिष्टधनप्रदः ऋणानुबद्धजन्तूनां ऋणमुख्यै फलप्रदः एकाकी चैकभक्तिश्च एकवाक्कायमानसः एकादश्यां स्वभक्तानां स्वतनोकृतनिष्कृतिः एकाक्षरपरज्ञानी एकात्मा सर्वदेशकृत् एकेश्वरप्रतीतिश्च एकरीत्या धृताखिलः ऐक्यानन्दगतद्वन्द्वः ऐक्यानन्दविधायकः ऐक्यकृदैक्यभूतात्मा ऐहिकामुष्टिकप्रदः ओङ्कारादर ओजस्वी औषधीकृतभस्मदः कथाकीर्तनपद्धत्यां नारदानुष्ठितं स्तुवन् कपर्ते क्लेशनाशी च कपिदासावतारकः कपर्ते पुत्ररक्षार्थामनुभूतददामयः कमलाश्लिष्टपादाब्जः कमलायतलोचनः कन्दर्पदर्पविध्वंसी कमनीयगुणालयः कर्ता कर्तान्यथा कर्ता कर्मयुक्तोऽप्यकर्मकृत् कर्मकृत् कर्मनिर्मुक्त कर्मा कर्मविचक्षणः कर्मबीजक्षयं कर्ता कर्मनिर्मूलनक्षमः कर्मव्याधिव्यपोही च कर्मबन्धविनाशकः कलिमलापहारी च कलौ प्रत्यक्षदैवतं कलियुगावतारश्च कल्युद्धभवभञ्जनः
कल्याणानन्तनामा च कल्याणगुणभूषणः कविदासगणुत्राता कष्टनाशकरौषधम् काकादीक्षितरक्षायां धुरीडोहमितीरकः कानाभिलादपीत्राता काननीपानदानकृत् कामजित्कामरूपी च कामसङ्कल्पवच्चितः कामितार्थप्रदाता च कामादिशत्रुनाशनः काम्यकर्तस्य सन्न्यस्तः कामेरासक्तिनाशकः कालश्च कालकालश्च कालातीतश्च कालकृत् कालदर्पविनाशी च कालरातज्जनक्षमः कालशुनकदत्तान्नं ज्वरं हरेदिति ब्रुवन् कालाग्निशत्रुसक्रोधः काशीरामसुरक्षकः कीर्तिव्याप्तदिगन्तश्च कुप्नीवीतकलेवरः कुम्भाराग्निशिशुत्राता कुष्ठरोगनिवारकः कूटस्थश्च कृतज्ञश्च कृत्स्नक्षेत्रप्रकाशकः कृत्सज्ञश्च कृपापूर्ण कृपया पालितार्भकः कृष्णरामशिवात्रेयमारुत्यादिस्वरूपधृत् केवलात्मानुभूतिश्च कैवल्यपददायकः कोविदः कोमलाङ्गश्च कोपव्याजशुभप्रदः कोऽहमिति दिवानक्तं विचारमनुशासकः क्लिष्टरक्षाधुरीणश्च क्रोधजित्क्लेशनाशनः गगनसूक्ष्मविस्तारः गम्भीरमधुरस्वरः गङ्गातीरनिवासी च गङ्गोत्पत्तिपदाम्बुजः गङ्गागिरिरितिख्याता यतिश्रेष्ठनसंस्तुतः गन्धपुष्पाक्षतैः पूज्य गतिविद्गतिसूचकः गह्वरेष्ठपुराणश्च गर्वमात्सर्यवर्जितः गाननृत्यविनोदश्च गालवन्कर्वरप्रदः गिरीशशत्रुसत्यागी गीताचार्यः स एव हि गीताद्भुतार्थवक्ता च गीतारहस्यसम्प्रदः गीताज्ञानमयश्चासौ गीतापूर्णोपदेशकः गुणातीतो गुणात्मा च गुणदोषविवर्जितः गुणागुणेषु वर्तन्त इत्यानासक्तिसुस्थिरः गुप्तो गुहाहितो गूढो गुप्तसर्वनिबोधकः गुर्वं घृतीव्रभक्तिश्चेत्तदेवालमितीरयन् गुरुर्गुरुतमो गुह्यो गुरुपादपरायणः गुर्वी साङ्घ्रिसदाध्याता गुरुसन्तोषवर्धनः गुरुप्रेमसमालब्धपरिपूर्णस्वरूपवान् गुरूपासनसंसिद्धः गुरुमार्गप्रवर्तकः गुर्वात्मदेवता बुद्ध्या ब्रह्मानन्दमयस्तथा गुरुः समाधिपार्श्वस्थ निम्बच्छायानिवासकृत् गुरुवेङ्कुशसम्प्राप्त वस्त्रेष्टिका सदा धृतः गुरुपरम्परादिष्ट सर्वत्यागपरायणः गुरुपरम्पराप्राप्तः सच्चिदानन्दमूर्तिमान् गृहहीनमहाराजो गृहमेधिपराश्रयः गोपीं स्त्राता यथा कृष्णस्तथा नाच्नेकुलावनः गोपालगुण्डूरायादि पुत्रपौत्रादिवर्धनः गोष्पदीकृतकष्टाब्धिः गोदावरीतटागतः चतुर्भुजश्चतुर्बाहु निवारितनृसङ्कटः चमत्कारैः संक्लिष्टोद्भक्तिज्ञानविवर्धनः चन्दनालेपरुष्टानां दुष्टानां दर्शनक्षमः चन्दोर्करादिभक्तानां सदा पालननिष्ठितः चराचरपरिव्याप्तश्चर्मदाहेभ्यविक्रियः चन्भायाख्यपटेलार्थं चमत्कारसहायकृत् चिन्तामग्नपरित्राणे तस्य सर्वभारं वहः चित्रातिचित्रचारित्रश्चिन्मयानन्द एव हि चिरवासकृतर्बन्धैः शिरडीग्रामं पुनर्गतः चोरात्याहृतवस्तूनि दत्तान्येवेति हर्षितः छिन्नसंशय एवासौ छिन्नसंसारबन्धनः जगत्पिता जगन्माता जगत्त्राता जगद्धितः जगत्स्रष्टा जगत्साक्षी जगद्व्यापी जगद्गुरुः जगत्प्रभुर्जगन्नाथो जगदेकदिवाकरः जगन्मोहचमत्कारः जगन्नाटकसूत्रधृत् जगन्मङ्गलकर्ता च जगन्मायेति बोधकः जडोन्मत्तपिशाचा भोप्यन्तः सच्चित्सुखस्थितः जन्मबन्धविनिर्मुक्तः जन्मसाफल्यमन्त्रदः जन्मजन्मान्तरग्नश्च जन्मनाशरहस्यवित् जनजल्पमनात्यत्या जपसिद्धिमहाद्युतिः जप्तनामसु सन्तुष्टा हरिप्रत्यक्षभावितः जपप्रेरितभक्तश्च जप्यनामा जनेश्वरः जलहीनस्थले खिन्नभक्तार्थं जलसृष्टिकृत् जवारालीति मौलाना सेवने क्लिष्टमानसः
जातग्रामात् गुरुग्रामं तस्मात् पूर्वस्थलं व्रजन् जातिर्भेदमतैर्भेद इति भेदतिरस्कृतः जातिविद्याधनैश्चापि हीनानातरुदावनः जाम्बूनदपरित्यागे जागरूकावितप्रजः जायापत्यगृहक्षेत्रस्वजनस्वार्थवर्जितः जितद्वैतमहो मोहो जितक्रोधो जितेन्द्रियः जितकन्दर्पदर्पश्च जितात्मा जितशत्रिपुः जीर्णहूणालयस्थाने पूर्वजन्मकृतं स्मरन् जीर्णहूणालयं चात्य सर्वमत्यालयङ्करः जीर्णवस्त्रसमं मत्वा देहं त्यक्त्वा सुखं स्थितः जीर्णवस्त्रसमं पश्यन् त्यक्त्वा देहं प्रविष्टवान् जीवन्मुक्तश्च जीवानां मुक्तिसद्गतिदायकः ज्योतिःशास्त्ररहस्यज्ञ ज्योतिज्ञानप्रदस्तथा ज्योक्सूर्यं दृशा पश्यन् ज्ञानभास्करमूर्तिमान् ज्ञातसर्वरहस्यश्च ज्ञातब्रह्मपरात्परः ज्ञानभक्तिप्रदाश्चासौ ज्ञानविज्ञाननिश्चयः ज्ञानशक्तिसमारूढः ज्ञानयोगिव्यवस्थितः ज्ञानाग्निदग्धकर्मा च ज्ञाननिद्धूतकल्मषः ज्ञानवैराग्यसन्धाता ज्ञानसञ्छिन्नसंशयः ज्ञानापास्तमहामोहः ज्ञानीत्यात्मैव निश्चयः ज्ञानेश्वरी पठद्दैव प्रतिबन्धनिवारकः ज्ञानं ज्ञेयं ज्ञानगम्यं ज्ञातसर्वपरं मतः ज्योतिषां प्रथमज्योतिर्ज्योतिर्हीनद्युतिप्रदः तपःसन्दीप्ततेजस्वी तप्तकाञ्चनसन्निभः तत्त्वज्ञानार्थदर्शी च तत्त्वमस्यादिलक्षितः तत्त्ववित्तत्त्वमूर्तिश्च तन्द्रालस्य विवर्जितः तत्त्वमालाधरश्चैव तत्त्वसारविशारदः तच्चितान्तकदूतश्च तमसः परः उच्यते तात्या गणपतिप्रेष्ठस्तान्यानूर्गतिप्रदः तारकब्रह्मनामा च तमोरजो विवर्जितः तामरसदलाक्षश्च ताराबाह्यासुरक्षः तिलकपूजिताङ्घ्रिश्च तिर्यग्जन्तुगतिप्रदः तीर्थकृतनिवासश्च तीर्थपाद इति रतः तीव्रभक्तिनृसिंहादिभक्तालीभूर्यनुग्रहः तीव्रप्रेमविरागाप्ता वेङ्कटेशकृपानिधिः तुल्यप्रिया प्रियश्चैव तुल्यनिन्दात्मसंस्तुतिः तुल्याधिकविहीनश्च तुष्टसज्जनसंवृतः तृप्तात्मा च तृषाहीनस्तृणीकृतजगद्वसुः तैलीकृतजलापूर्णदीपसञ्ज्वलितालयः त्रिकालज्ञस्त्रिमूर्तिश्च त्रिगुणातीत उच्यते त्रियामायोगनिष्ठात्मा दशदिग्भक्तपालकः त्रिवर्गमोक्षसन्धाता त्रिपुटीरहितस्थितिः त्रिलोकस्वेच्छसंसारी त्रैलोक्यतिमिरापहः त्यक्तकर्मफलासङ्गस्त्यक्तभोगा सदा सुखी त्यक्तदेहात्मबुद्धिश्च त्यक्तसर्वपरिग्रहः त्यक्त्वा मायामयं सर्वं स्वे महिम्नं सदा स्थितः दण्डधृद्दण्डनार्हाणां दुष्टवृत्तेर्निवर्तकः दम्भदर्पातिदूरश्च दक्षिणामूर्तिरेव च दक्षिणादात्तकर्तृभ्यो दशधा प्रतिदायकः दक्षिणाप्रार्थनाद्वारा शुभकृत्तत्वबोधकः दयापरो दयासिन्धुस्तत्तात्रेयः स एव हि दरिद्रोऽयं दनीवेति भेदाचारविवर्जितः दहराकाशभानुश्च दग्धहस्तार्भकावनः दारिद्र्यदुःखभीतिज्ञो दामोदरवरप्रदः दानसौण्डस्तथा दान्तदानैश्चान्यान् वसं नयन् दानमार्गस्खलत्पादनानाचान्दुर्करावनः दिव्यज्ञानप्रदश्चासौ दिव्यमङ्गलविग्रहः दीनदयापरश्चासौ दीर्घतृप्तिनवत्सलः दुष्टानां दमने शक्तदुराधर्षतपोबलः दुर्भिक्षोऽप्यन्नदाता च दुरादृष्टविनाशकृत् दुःखशोकभयद्वेषमोहाद्याशुभनाशकः दुष्टनिग्रहशिष्टानुग्रहरूपमहाव्रतः दुष्टमूर्खजडादीनामप्रकाशस्वरूपवते दुष्टजन्तुपरित्राता दूरवर्तिसमस्तदृक् दृश्यं नश्यं न विश्वास्यमिति बुद्धिप्रबोधकः दृश्यं सर्वं हि चैतन्यमित्यानन्दप्रतिष्ठः देहे विगिलिताशश्च देहायात्रार्थमन्नबुक् देहो गेहस्ततो मान्तु निन्ये गुरुरितीरकः देहात्मबुद्धिहीनश्च देहमोहप्रभञ्जनः देहो देवालयस्तस्मिन् देवं पश्येत्युदीरयन्
दैवी सम्पत्प्रपूर्णश्च देशोद्धारसहायकृत् द्वन्द्वमोहविनिर्मुक्तद्वन्द्वातीतविमत्सरः द्वारकामायि वासी च द्वेषद्रोहविवर्जितः द्वैताद्वैतविशिष्टादीन् काले स्थाने विबोधकः धनहीनान् धनाढ्यां च समदृष्ट्यैव रक्षकः धनदेन समत्यागी धरणीधरसन्निभः धर्मज्ञो धर्मसेतुश्च धर्मस्थापनसम्भवः धूमाले उपासनी पत्न्यो निर्वाणे सद्गतिप्रदः धूपखेडा पटेल चान्भाई नष्टा स्वस्थानसूचकः धूमयानात् पतत्पाथे वारपत्नी सुरक्षकः ध्यानावस्थितचेताश्च धृत्युत्साहसमन्वितः नतजनावनश्चासौ नरलोकमनोरमः नष्टदृष्टिप्रदाता च नरलोकविडम्बनः नागसर्पे मयूरे च समारूढषडाननः नानाचान्दोर्कमाहूया तत्सत्कत्यै कृतोद्यमः नानानिह्नोन्करस्यान्ते स्वाङ्घ्रिध्यानलयप्रदः नानादेशाभिधाकारो नानाविधिसमज्जितः नारायणमहाराजसंश्लाघितपदाम्बुजः नारायणपरश्चैव तथासौ नामवर्जितः निगृहीतेन्द्रियग्राम निगमागमगोचरः नित्यसर्वगतस्थाणुर्नित्यतृप्तो निराश्रयः नित्यान्नदानधर्मिष्ठो नित्यानन्दप्रवाहकः नित्यमङ्गलधामा च नित्याग्निहोत्रवर्धनः नित्यकर्मनियोक्ता च नित्यसत्त्वस्थितस्तथा निम्बपादपमूलस्थ निरन्तराग्निरक्षिता निस्पृहो निर्विकल्पश्च निरङ्कुशगतागतिः निर्जितकामनादोष निराशश्च निरञ्जनः निर्विकल्पसमाधिस्थो निरपेक्षश्च निर्गुणः निद्वन्द्वो नित्यसत्त्वस्थो निर्विकारश्च निश्चलः निरालम्बो निराकारो निवृत्तगुणदोषकः लोल्करविजयानन्द महिषां गतिदायकः नरसिंहगणोदास दत्तप्रचारसाधनः नैष्ठिकब्रह्मचर्यश्च नैष्कर्म्यपरिनिष्ठितः पण्डरी पाण्डुरङ्गाख्या पाटिल तात्याजी मातुलः पतितपावनश्चासौ पत्रिग्रामसमुद्भवः पदविसृष्टगङ्गाम्भः पदाम्बुजनतावनः परब्रह्मस्वरूपी च परमकरुणालयः परतत्त्वप्रदीपश्च परमार्थनिवेदकः परमानन्दनिस्यन्द परं ज्योतिः परात्परः परमेष्ठी परं धाम परमेश्वर एव सः परमसद्गुरुश्चासौ परमाचार्य उच्यते परधर्मभयाद्भक्तान् स्वे स्वे धर्मे नियोजकः परार्थैकान्तसम्भूतिः परमात्मा परागतिः पापतापौघसंहारी पामरव्याजपण्डितः पापाद्धासं समाकृष्य पुण्यमार्गप्रवर्तकः पिपीलिकासुखान्नदः पिशाचेष्वव्यवस्थितः पुत्रकामेष्ठियागादे हृते सन्तानवर्धनः पुनरुज्जीवितप्रेम पुनरावृत्तिनाशकः पुनः पुनरिहागम्य भक्तेभ्यः सद्गतिप्रदः पुण्डरीकायताक्षश्च पुण्यश्रवणकीर्तनः पुरन्दरादिभक्ताग्र्य परित्राणधुरन्धरः पुराणपुरुषश्चासौ पुरीशः पुरुषोत्तमः पूजापराङ्मुखः पूर्णवैराग्यशोभितः पूर्णानन्दस्वरूपी च तथा पूर्णकृपानिधिः पूर्णचन्द्रसमाह्लादी पूर्णकामश्च पूर्वजः प्रणतपालनोद्युक्त प्रणतातिहरस्तथा प्रत्यक्षदेवतामूर्तिः प्रत्यगात्मनिदर्शकः प्रपन्नपारिजातश्च प्रपन्नानां परागतिः प्रमाणातीतचिन्मूर्तिः प्रमादाभिधमृत्युजित् प्रसन्नवदनाश्चासौ प्रसादाभिमुखत्युतिः प्रशस्तवाक्प्रशान्तात्मा प्रियसत्यमुदाहरन् प्रेमदः प्रेमवश्यश्च प्रेममार्गैकसाधनः बहुरूपनिगूढात्मा बलदृप्ततमक्षमः बलातिदर्पभय्याजी महागर्वविभञ्जनः बुधसन्तोषदश्चैव बुधजनावनः बृहद्बन्धविमोक्ता च बृहद्भारवः क्षमः ब्रह्मकुलसमुद्भूता ब्रह्मचारिव्रतस्थितः ब्रह्मानन्दामृते मग्नः ब्रह्मानन्द स एव च ब्रह्मानन्दलसदृष्टि ब्रह्मवादी बृहच्छ्रवः ब्राह्मणस्त्रीविसृष्टोल्का तज्जितश्वाकृतिस्तथा
ब्राह्मणानामसेदिस्थः ब्रह्मण्यो ब्रह्मवित्तमः भक्तदासगणुप्राणमानवृत्त्यादिरक्षकः भक्त्यान्तन्तहितैषी च भक्ताश्रितदयापरः भक्तार्थे धृतदेहश्च भक्ताते दग्धहस्तकः भक्तपरागतिश्चासौ भक्तवत्सल एव च भक्तमानसवासी च भक्तातिसुलभस्तता भक्तभवाप्तिपोतश्च भगवान् भजतां सुहृत् भक्तसर्वस्वहारी च भक्तानुग्रहकातरः भक्तरास्यादि सर्वेषाम् अमोघाभयसम्प्रदः भक्तावनसमर्थश्च भक्तावनधुरन्धरः भक्तभावपराधीनः भक्तात्यन्तपरौषधम् भक्तावनप्रतिज्ञश्च भजतामिष्टकामधुक् भक्तहृत्पद्मवासी च भक्तिमार्गप्रदर्शकः भक्ताशयविहारी च भक्तसर्वमलापहः भक्तबोधैकनिष्ठश्च भक्तानां सद्गतिप्रदः भद्रमार्गप्रदर्शी च भद्रं भद्रमिति ब्रुवन् भद्रश्रवश्च बन्नुमायी साध्वी महितशासनः भयसन्त्रस्तकापत्ते मोघाभयवरप्रदः भयहीनो भयत्राता भयकृद्भयनाशनः भववारिधिपोतश्च भवलुण्ठनकोविदः भस्मदाननिरस्ताधिव्याधिदुःखाशुभाकिलः भस्मसात्कृतभक्तारी भस्मसात्कृतमन्मतः भस्मपूतमसेदिस्थ भस्मदग्धाखिलामयः भागोजीकुष्ठरोगज्ञ भाषाखिलसुवेदितः भाष्यकृद्भावगम्यश्च भारसर्वपरिग्रहः भागवतसहायश्च भावनाशून्यतः सुखी भागवतप्रधानश्च तथा भागवतोत्तमः भाटे द्वेषं समाकृष्य भक्तिं तस्मै प्रदत्तवान् भिल्लरूपेण दत्तां भिक्षान्नदानशेषभुक् भिक्षाधर्ममहाराजो भिक्षौघदत्तभोजनः भीमाजीक्षय पापज्ञस्तथा भीमबलान्वितः भीतानां भीतिनाशी च तथा भीषणभीषणः भीषाचालितसूर्याग्निमघवन्मृत्युमारुतः भुक्तिमुक्तिप्रदाता च भुजगात्रक्षितप्रजः भुजङ्गरूपमाविश्य सहस्रजनपूजितः भुक्ता भोजनदातॄणां दग्धप्रागुत्तराशुभः भोटिद्वारा गृहं बद्ध्वा कृतसर्वमतालयः भूभृत्समोपकारी च भूमासौ भूषयस्तथा भूतशरण्यभूतश्च भूतात्मा भूतभावनः भूतप्रेतपिशाचादीन् धर्ममार्गे नियोजयन् भृत्यस्य भृत्यसेवाकृद्भृत्यभारवहस्तथा भेकं दत्तवरं स्मृत्वा सर्पस्यादपि रक्षकः भोगैश्वर्येष्वसक्तात्मा भैषज्येभिषजाम्बरः मार्गरूपेण भक्तस्य रक्षणे तेन ताडितः मन्त्रघोषमसेदिस्थः मदाभिमानवच्चितः मधुपानमृषासक्तिं दिव्यशक्त्या व्यपोहकः मसीध्यां तुलसीपूजामग्निहोत्रं च शासकः महावाक्यसुधामग्नः महाभागवतस्तथा महानुभावतेजस्वी महायोगेश्वरश्च सः महाभयपरित्राता महात्मा च महाबलः माधवराय देशपाण्डे सख्युः साहाय्यकृत्तथा मानापमानयोस्तुल्यः मार्गबन्धुश्च मारुतिः मायामानुषरूपेण गूढैश्वर्यपरात्परः मार्गस्थदेव सत्कारः कार्य इत्यनुशासिता मारीग्रस्थबूटीत्राता माचालोच्छिष्टभोजनः मिरीकरं सर्पगण्डात् दैवाज्ञाप्तात् विमोचयन् मितवाक्मितभुक्चैव मित्रे शत्रौ सदा समः मीनातायी प्रसूत्यत्तं प्रेषिताय रथं ददत् मुक्तसङ्गानं वादी मुक्तसंस्कृतिबन्धनः मुहुर्देवावतारादीनामोच्चारणनिवृतः मूर्तिपूजानुशास्ता च मूर्तिमानप्यमूर्तिमान् मूले शास्त्री गुरुर्गोलप महाराजस्य रूपधृत् मृतसूनं समाकृष्य पूर्वमातरे योजयन् मृदालयनिवासी च मृत्युभीतव्यपोहकः मेघश्यामाय पूजार्थं शिवलिङ्गमुपाहरन् मोहकलिलतीर्णश्च मोहसंशयनाशकः मोहिनीराजपूजायां कुलकर्ण्यप्पानियोजकः मोक्षमार्गसहायश्च मौनव्याख्याप्रबोधकः यज्ञदानतपोनिष्ठ यज्ञशिष्टान्नभोजनः यतीन्द्रियमनोबुद्धिः यतिधर्मसुपालकः
यतो वाचो निवर्तन्ते तदानन्दसुनिष्ठितः यत्नातिशयसेवाप्त गुरुपूर्णकृपाबलः यथेच्छ सूक्ष्मसञ्चारे यथेष्टदानधर्मकृत् यन्त्रारूढं जगत्सर्वं मायया भ्रामयत् प्रभुः यमकिङ्करसन्त्रस्ता सामन्तस्य सहायकृत् यमदूतपरिक्लिष्टा पुरन्दरसुरक्षकः यमभीतिविनाशी च यवनालयभूषणः यशसापि महाराज यशः पूरितभारतः यक्षरक्षः पिशाचानां सान्निध्यादेव नाशकः युक्तभोजननिद्रश्च युगान्तरचरित्रवित् योगशक्तिचित्तस्वप्नः योगमायासमावृतः योगवीक्षणसन्दत्ता परमानन्दमूर्तिमान् योगिभिध्यानगम्यश्च योगक्षेमवहस्तथा रथस्य रजताश्वेषो हृतेष्वम्लानमानसः रसश्च रससारज्ञः रसनारसजिज्जसः रसोऽप्यस्य परं दृष्ट्वा निवर्तितमहाशयः रक्षणात् पोषणात् सर्वपितृमातृगुरुप्रभुः रागद्वेषवियुक्तात्मा राकाचन्द्रसमाननः राजीवलोचनश्चैषः राजभिक्षाभिवन्दितः रामभक्तिप्रपूर्णश्च रामरूपप्रदर्शकः रामसारूप्यलब्धश्च रामसायीति विश्रुतः रामदूतमयश्चासौ राममन्त्रोपदेशकः राममूर्त्यादिसङ्कर्ता रासनेकुलवर्धनः रुद्रतुल्यप्रकोपश्च रुद्रकोपदमक्षमः रुद्रविष्णुकृताभेदः रूपिणी रूप्यमोहजित् रूपे रूपे चिदात्मानां पश्यध्वमिति बोधकः रूपाद्रूपान्तरं यातो मृत इत्यभयप्रदः रेगे शिशौ तथान्दस्य सतां गतिविधायकः रोगदारिद्र्यदुःखादीन् भस्मदानेन वारयन् रोदनाथाथ चित्तश्च रोमहर्षादवाकृतिः लघ्वासीलघुनिद्रश्च लब्धा स्वग्रामनिस्तुतः लगुडोद्धृतरोहिल्लास्तम्भनाथर्पनाशकः ललिताद्भुतचारित्रः लक्ष्मीनारायणस्तथा लीलामानुषदेहास्थो लीलामानुषकर्मकृत् लेले शास्त्रश्रुतिप्रीत्यामसीदिवेदघोषणः लोकाभिरामो लोकेशो लोलुपत्वविवर्जितः लोकेषु विहरंश्चापि सच्चिदानन्दसंस्थितः लोणिवाण्यगणोदासं महापायाद्विमोचकः वस्त्रवत्वपुरुद्वीक्ष्य स्वेच्छत्यक्तकलेवरः वस्त्रवत्तेहमुत्सज्य पुनर्देहं प्रविष्टवान् वन्ध्यादोषविमुक्त्यर्थं तद्वस्त्रेणारिकेलदः वासुदेवैकसन्तुष्टिः वादद्वेषमदाप्रियः विद्याविनयसम्पन्नो विधेयात्मा च वीर्यवान् विवक्तदेशसेवी च विश्वभावनभावितः विश्वमङ्गलमाङ्गल्यो विषयात् संहृतेन्द्रियः वीतरागभयक्रोधः वृद्धां दीक्षणसम्प्रदः वेदान्ताम्बुजसूर्यश्च वेदिस्थाग्निविवर्धनः वैराग्यपूर्णचारित्रः वैकुण्ठप्रियकर्मकृत् वैहायसगतिश्चासौ व्यामोहप्रशमौषधम् शत्रुच्छेदैकमन्त्रं स शरणागतवत्सलः शरणागतभीमाजी स्वान्धभेकादिरक्षकः शरीरस्थ शरीरानेकसंभृतः शश्वत्परार्थसर्वेहः शरीरकर्मकेवलः शाश्वतधर्मगोप्ता च शान्तिदान्तिविभूषितः शिरस्तम्भितगङ्गाम्भः शान्ताकारः स एव च शिष्टधर्ममनुप्राप्य मौलानापादसेवितः शिवदः शिवरूपश्च शिवशक्तियुतस्तथा सिरीयानसुतोद्वाहं यथोक्तं परिपूरयन् शीतोष्णसुखदुःखेषु समः शीतलवाक्सुतः शिर्डिन्यस्तगुरोत्तेहः शिर्डित्यक्तकलेबरः शुक्लाम्बरधरश्चैव शुद्धसत्त्वगुणस्थितः शुद्धज्ञानस्वरूपश्च शुभाशुभविवर्जितः शुभ्रमार्गेण नेतान्रोन् तद्विष्णोः परं पदम् शेलुगुरुकुले वासी शेषसायी तथैव च श्रीकण्ठः श्रीकरः श्रीमान् श्रेष्ठः श्रेयो विधायकः श्रुतिस्मृतिशिरोरत्नविभूषितपदाम्बुजः श्रेयान् स्वधर्म इत्युक्त्वा स्वे स्वे धर्मनियोजकः सखा रामसशिष्यश्च सकलाश्रयकामदुक् सुगुणो निर्गुणश्चैव सच्चिदानन्दमूर्तिमान्
सज्जनमानसव्योमराजमानसुधाकरः सत्कर्मनिरतश्चासौ सत्सन्तानवरप्रदः सत्यव्रतश्च सत्यं च सत्सुलभोऽन्यदुर्लभः सत्यवाक् सत्यसङ्कल्पः सत्यधर्मपरायणः सत्यपराक्रमश्चासौ सत्यद्रष्टा सनातनः सत्यनारायणश्चासौ सत्यतत्त्वप्रबोधकः सत्पुरुषः सदाचारः सदा परहिते रतः सदा क्षिप्तनिजानन्दः सदानन्दश्च सद्गुरुः सदा जनहितोत्युक्तः सदात्मा च सदाशिवः सदा त्रचित्तसद्रूपी सदा श्रेयः सदा जितः सन्न्यासयोगयुक्तात्मा सन्मार्गस्थापनव्रतः सबीजं फलमादाय निर्बीजं परिणामकः समदुःखसुखस्वस्थः समलोष्टाश्मकाञ्चनः समर्थसद्गुरुश्रेष्ठः समानरहितश्च सः समाश्रितजनत्राणाव्रतपालनतत्परः समुद्रसमगाम्भीर्यः सङ्कल्परहितश्च सः संसारतापहार्यं गृही तथा संसारवर्जितः संसारोत्तारणामा च सरोजदलकोमलः सर्पादिभयहारी च सर्परूपेऽप्यवस्थितः सर्वकर्मफलत्यागी सर्वत्र समवस्थितः सर्वतः पाणिपादश्च सर्वतोक्षिशिरोमुखः सर्वतः श्रुतिमन्मूर्तिः सर्वमावृत्य संस्थितः सर्वधर्मसमत्राता सर्वधर्मसुपूजितः सर्वधर्मान् परित्यज्य गुर्वीशं शरणं गतः सर्वधी साक्षिभूतश्च सर्वनामाभिसूचितः सर्वभूतान्तरात्मा च सर्वभूताशयस्थितः सर्वभूतादिवासश्च सर्वभूतहिते रतः सर्वभूतात्मभूतात्मा सर्वभूतसुहृच्च सः सर्वभूतनिशोन्निद्रः सर्वभूतसमाधृतः सर्वज्ञः सर्ववित् सर्वः सर्वमतसुसम्मतः सर्वब्रह्ममयं द्रष्टा सर्वशक्त्युपबृंहितः सर्वसङ्कल्पसन्न्यासे तथा सर्वसङ्गविवर्जितः सर्वलोकशरण्यश्च सर्वलोकमहेश्वरः सर्वेशः सर्वरूपी च सर्वशत्रुनिबर्हणः सर्वैश्वर्यैकमन्त्रं च सर्वेप्सितफलप्रदः सर्वोपकारकारी च सर्वोपास्यपदाम्बुजः सहस्रशीर्षमूर्तिश्च सहस्राक्षः सहस्रपात् सहस्रनामसुश्लाघी सहस्रनामलक्षितः साकारोऽपि निराकारः साकारात् च सुमानितः सायीति सज्ञानैः प्रोक्तः सायि देवः स एव हि सायिराम सायिनाथश्च सायीशः सायि सत्तमः सालोक्यसाष्टिसामीप्य सायुज्यपददायकः साक्षात्कृतहरिप्रीत्या सर्वशक्तियुतश्च सः साक्षात्कारप्रदाता च साक्षान्मन्मथमर्थनः सिद्धेशः सिद्धसङ्कल्पः सिद्धिदः सिद्धवाङ्मुखः सुकृतदुष्कृतातीतः सुखे गविगतस्पृहः सुखदुःखसमश्चैव सुधास्यन्दिमुखोज्ज्वलः स्वेच्छामात्रजडद्देहः स्वेच्छोपात्ततनुस्तथा स्वीकृतभक्तरोगश्च स्वे महिम्नि प्रतिष्ठितः हरिसाठे तथा नानां कामादे परिरक्षकः हर्षामर्षभयोद्वेगैर्निर्मुक्तविमलाशयः हिन्दू मुस्लिं समूहानां मैत्रीकरणतत्परः ओङ्कारेणैव सुक्षिप्तं स्तब्धप्रचण्डमारुतः हृदयग्रन्थिभेदी च हृदयग्रन्थिवर्जितः शान्तानन्तदौर्जन्यः क्षितिपालादिसेवितः क्षिप्रप्रसाददाता च क्षेत्रीकृतस्वशिर्डिकः इति श्री साई सहस्रनामस्तोत्रम्। विद्महे सच्चिदानन्दाय धीमहि तन्नो साई प्रचोदयात्। ॐ शिरिडीवासाय विद्महे सच्चिदानन्दाय धीमहि तन्नो
तन्नो साई प्रचोदयात्। शिरिडीवासाय विद्महे सच्चिदानन्दाय धीमहि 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 तन्नो साई प्रचोदयात्।
सच्चिदानन्दाय धीमहि तन्नो साई प्रचोदयात्। शिरिडीवासाय विद्महे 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 सच्चिदानन्दाय धीमहि तन्नो साई प्रचोदयात्।
शिरिडीवासाय विद्महे सच्चिदानन्दाय धीमहि तन्नो साई प्रचोदयात्। शिरिडीवासाय विद्महे सच्चिदानन्दाय धीमहि तन्नो साई प्रचोदयात्। शिरिडीवासाय विद्महे सच्चिदानन्दाय धीमहि तन्नो साई प्रचोदयात्। शिरिडीवासाय विद्महे सच्चिदानन्दाय धीमहि तन्नो साई प्रचोदयात्। शिरिडीवासाय विद्महे सच्चिदानन्दाय धीमहि तन्नो साई प्रचोदयात्। शिरिडीवासाय विद्महे सच्चिदानन्दाय धीमहि तन्नो साई प्रचोदयात्। शिरिडीवासाय विद्महे सच्चिदानन्दाय धीमहि तन्नो साई प्रचोदयात्। शिरिडीवासाय विद्महे सच्चिदानन्दाय धीमहि तन्नो साई प्रचोदयात्। शिरिडीवासाय विद्महे सच्चिदानन्दाय धीमहि तन्नो साई प्रचोदयात्। शिरिडीवासाय विद्महे सच्चिदानन्दाय धीमहि तन्नो साई प्रचोदयात्। शिरिडीवासाय विद्महे सच्चिदानन्दाय धीमहि तन्नो साई प्रचोदयात्। शिरिडीवासाय विद्महे सच्चिदानन्दाय धीमहि तन्नो साई प्रचोदयात्। शिरिडीवासाय विद्महे सच्चिदानन्दाय धीमहि तन्नो साई प्रचोदयात्। शिरिडीवासाय विद्महे सच्चिदानन्दाय धीमहि तन्नो साई प्रचोदयात्। शिरिडीवासाय विद्महे सच्चिदानन्दाय धीमहि तन्नो साई प्रचोदयात्।
धीमहि तन्नो साई प्रचोदयात्। शिरिडीवासाय विद्महे सच्चिदानन्दाय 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 धीमहि तन्नो साई प्रचोदयात्।
विद्महे सच्चिदानन्दाय धीमहि तन्नो साई प्रचोदयात्। शिरिडीवासाय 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 विद्महे सच्चिदानन्दाय धीमहि तन्नो साई प्रचोदयात्।
विद्महे सच्चिदानन्दाय धीमहि तन्नो साई प्रचोदयात्। शिरिडीवासाय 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 विद्महे सच्चिदानन्दाय धीमहि तन्नो साई प्रचोदयात्।
विद्महे सच्चिदानन्दाय धीमहि तन्नो साई प्रचोदयात्। शिरिडीवासाय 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 विद्महे सच्चिदानन्दाय धीमहि तन्नो साई प्रचोदयात्।
विद्महे सच्चिदानन्दाय धीमहि तन्नो साई प्रचोदयात्। शिरिडीवासाय विद्महे सच्चिदानन्दाय धीमहि तन्नो साई प्रचोदयात्।